This timeless Guru Ashtakam has inspired devotees for centuries. Listen with faith. शरीरं सुरूपं तथा वा कळत्रं यशश्चारुचित्रं धनं मेरुतुल्यं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे तदक्किं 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 कळत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवे सर्वमेतादिजातम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे तदक्किं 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 सदङ्गाधिवेदो मुखे शास्त्रविद्या कवित्वाधिगद्यं सुपद्यं करोति मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे तदक्किं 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 विदेशेषु मन्या स्वदेशेषु धन्या सदा कार्यवृत्तेषु मातो न छाया मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे तदक्किं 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 क्षमामण्डले भूपभूपाढवृन्दा सदा सेवितं यस्य पादारविन्दम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे तदक्किं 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 यशेमगताधिक्षुदानप्रताप जगद्वास्तु सर्वं करे यत्प्रसादात् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे तदक्किं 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 न भोगे न योगे न वाधिराजं न कान्तामुखी नैव विष्टेष्टु चित्तं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे तदक्किं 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 अरण्येन वा स्वास्य गेहेन कार्ये न देहे मनोवार्तिते मे त्वनर्क्ये मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे तदक्किं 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 गुरोरष्टकं यः पठे पुण्यदेहे यतिर्भूपतिर्ब्रह्मचार्ये च गेहे लभे वाञ्छितार्थं पदं ब्रह्मसंजं गुरोरुक्तवाक्ये मनो यस्य लग्नम् ॐ श्री गुरुभ्यो नमः ॐ श्री गुरुभ्यो नमः ॐ श्री गुरुभ्यो नमः।